तृतीयस्कन्धः अथ अष्टाविंशोऽध्यायः 28th chapter from श्लोका 1. श्रीभगवानुवाच योगस्य लक्षणं वक्ष्ये सबीजस्य नृपात्मजे मनो येनैव विधिना प्रसन्नं याति सत्पथम् स्वधर्माचरणं शक्त्या विधर्माच निवर्तनम् दैवालब्धेन सन्तोष आत्मविच्छरणार्चनम् ग्राम्यधर्मनिवृत्तिश्च मोक्षधर्मरतिस्तथा मितमेध्यागनं शश्वत् विविक्तक्षेमसेवनम् हिंसा सत्यमस्तेयम् यावदर्थपरिग्रहः ब्रह्मचर्यं तपःशौचम् स्वाध्यायः पुरुषार्चनम् मौनं सदा सनजयस्थैर्यम् प्राणजय शनैः प्रत्याहारश्च इन्द्रियाणाम् विषयान् मनसा हृदि स्वधिष्ठानाम् एकदेशे
मनसा प्राणधारणम् वैकुण्ठलीलाभिध्यानम् समाधानं तथात्मनः एतैरन्यैश्च पतिभिः मनोदुष्टमसत्पथम् बुद्ध्या युञ्जीत शनकैः हितप्राणो ह्यतन्त्रितः शुचौ देशे प्रतिष्ठाप्य विचितासन आसनम् तस्मिन् सुस्थितमासीन ऋजुकाय समभ्यसेत् प्राणस्य चोदयेन्मार्गम् पूरकुम्भकरेचकैः प्रतिकूलेन वाचित्तम् यथा स्थिरमचञ्चलम् मनोचिरात् स्याद्विरजम् हितश्वासस्य योगिनः वायुवग्निभ्यां यथा लोहम् वातं त्यजति वैमलम् प्राणायामैर्दहे दोषात् धारणाभिश्च किल्बिषान् प्रत्याहारेण संसर्गान् ध्यानेन नीश्वरान् गुणान्
यदा मनस्त्वं विरजम् योगेन सुसमाहितम् आस्था भगवतो ध्यायेत् स्वनासाग्रावलोकनः स्वनासाग्रावलोकनः प्रसन्नवदना भोजम् पद्मगर्भारुणेक्षणम् नीलोत्पलदलश्यामम् शङ्खचक्रगदाधरम् लसत्पङ्कजकिञ्जल्क कीटकौशेयवाससम् श्रीवत्सवक्षसम्भ्राजत् कौस्तुभामुक्तकन्धरम् मत्तद्विरेफकलया परितं वनमालया स्वराज्यहारवलय किरीटाङ्गदनूपुरम् काञ्चीगुणोलसच्छ्रोणिम् हृदयाम्भोजविस्तरम् दर्शनीयतमं शान्तम् मनोनयनवर्धनम् दर्शनं शश्वत् सर्वलोकनमस्कृतम् अन्तं वयसि कैशोरे नृत्यानुग्रहकातरम् सर्वदा
तीर्थयशतम् कीर्तनी अतीर्थयशतम् पुण्यश्लोकयशत्करम् ध्याये देवं समग्रांगम् यावन्नच्यवते मनः कीर्तने अतीर्थयशतम् पुण्यश्लोकयशत्करम् ध्याये देवं समग्रांगम् यावन्नच्यवते मनः इतं व्रजन्तमासीनम् शयानं वा गुहाशयम् प्रेक्षणीये हितं ध्यायेत् शुद्धभावेन चेतसा लब्धपदं चित्तम् सर्वायव अवयव संस्थितम् विलक्ष्यैकत्र संयुज्यात् अंगे भगवतो मुनिः संचिन्तये भगवतः चरणारविन्दम् वज्राङ्कुशध्वज सरोरुहलाञ्छलाढ्यम् उत्तुङ्गरक्तविलसन्नखचक्रवाण यच्छौच निःसृत परित्रवरोधकेन तीर्थेन मूर्ध्यति कृतेन शिव शिवो भूत् यातुर्वनश्रमलशैलनिसृष्टवज्रम् ध्याये चिरं भगवतः चरणारविन्दम् ध्याये चिरं भगवतः चरणारविन्दम् ध्याये
जानद्वयं जलजलोचनया जनन्या लक्ष्म्याखिलस्य सुरवन्दितया विधातुः पूर्वोर्निधाय करपल्लवरोचिषा यत् संलालितं हृदि विभोरभवस्य कुर्यात् सुपर्णभुजयोर् अधिशोभमानौ ओजो निधि अकसिका कुसुमावभासौ व्यालम्बिपीतवरवाससि वर्तमान काञ्चीकलापपरिरम्बिनि तम्बबिम्बम् नाभिहृदं भुवनकोशगुहोदरस्थम् यत्रात्मयोनिदिशनाखिललोकपद्मम् मूढं हरिन्मणिवृषत्तनयोरमुष्य न्याये द्वयं विशदहारमयूखगौरम् वक्षोदिवासमृषभस्य महाविभूतेः पुंसा मनोनयन निर्वृतिमादधानम्
कण्ठं च कौस्तुभमणेरधिभूषणार्थम् कण्ठं च कौस्तुभमणेरधिभूषणार्थं कण्ठं च कौस्तुभमणेरधिभूषणार्थं कुर्यान्मनस्यखिललोकनमस्कृतस्य कुर्यान्मनस्य किल लोकनमस्कृतस्य कुर्यान्मनस्य किल लोकनमस्कृतस्य पक्षादिवादमृषभस्तमहाविभूतेः ऊर्ध्वं मनोमेवयन्तिमावतारं कण्ठं च कौस्तुभमणेरधिभूषणार्थं कुर्यान्मनस्य किल लोकनमस्कृतस्य बाहुंश्च मन्दरगिरेः परिवर्तनेन बाहुं च मन्दरगिरेः परिवर्तनेन बाहुं च मन्दरगिरेः परिवर्तनेन निर्लिप्तबाहुबलयान् अभिलोकपालान् संचिन्तये दशशतारमसह्यते जहान् असह्यते जहान् शङ्खं च तत्करसरोरुहराजहंसम् कौमोदकीं भगवतो दयितां स्मरेत दिग्धामरातिभटशोणितकर्दमेन माला मधुव्रतवरूतगिरोपघुष्टाम् चैतस्य तत्त्वममलं मणिमस्य कंठे प्रत्यानुकम्पितदिहेह गृहीतमूर्ते संचिन्तयेद् भगवतो वदनारविन्दम् यद्विस्फुरन् मकरकुण्डलवल्गितेन विद्योतितामलकपोलम् उदारणासम् यच्छ्रीनिकेतमलिभिः परिसेव्यमानम्
त्वया कुटिलकुन्तलवृन्दजिष्टम् भूत्या त्वया हीनद्वयाश्रयमधिक्षिपद् अब्जनेत्रम् ध्यायेन्मनोमयमतन्द्रित उल्लसद्भ्रू तस्यावलोकमधिकं कृपयाति घोर तापत्रयोपशमनाय निसृष्टमक्ष्णोः स्मितानुगुणितं विपुलप्रसादम् ध्याये चिरं विपुलभावनया गुहाया संहरेरवनताखिललोकतीव्र शोकासु सागर विशोषणमत्युदारम् सम्मोहनाय रचितं निजमाययास्य भूमण्डलं मुनिकृते मकरध्वजस्य ध्यानायनं प्रहसितं बहुलादनोष्ट आसारुणायित तनुद्विजकुन्दपङ्क्ति ध्याये स्वदेह कुहरे वसितस्य विष्णोः भक्त्यार्द्रयार्पितमनान पृथक् दृक्षेत्
नमः। श्री हरे